शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजा आननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे एकदन्तमुपास्महे। हर हर शंकर जय जय शंकर, हर हर शंकर पालय मां। शंकर गुरुवे शरणं शरणं, मंगलनायक शरणं शरणं। शिवरूपे मम शरणं शरणं, शक्तिरूपे मम शरणं शरणं। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। विष्णुरूपे मम शरणं शरणं, लक्ष्मीरूपे मम शरणं शरणं। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। ब्रह्मरूपे मम शरणं शरणं, सरस्वतीरूपे शरणं शरणं। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। गणपतिरूपे शरणं शरणं, षण्मुखरूपे शरणं शरणं। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। श्रीसूर्यमूर्ति शरणं शरणं, श्रीचक्ररूपे शरणं शरणं। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। दक्षिणामूर्तये शरणं शरणं, हरिहर शंकर जय जय शंकर। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। हर हर शंकर कामाक्षि शंकर, हर हर शंकर कांची शंकर। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। हर हर शंकर कालडि शंकर जय जय शंकर, कामकोटि शंकर। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। शंकर गुरुवे शरणं शरणं, मंगलनायक शरणं शरणं। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। हर हर शंकर जय जय शंकर, हर हर शंकर पालय माम्। ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदां शृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेर्वाणी वदे वीणामित्र्यवतु वाग्देव्यै नमः। शङ्कररूपेण मच्चित्तं पङ्कीकृतमबोधया किङ्करीयस्य सामाया शङ्कराचार्यमाश्रये प्रह्लादवरदो देवो योगसिंहः परो हरिः नृसिंहोपासकं तन्तुसिंहगुरुं भजे। श्रीसच्चिदानन्दशिवाभिरव्यं नृसिंहभारतविशान्तितीन्द्रान् विद्यानिधीन् मन्त्रनिधीन् सदात्मनिष्ठां भजे माधवशम्भुरूपः। सदात्मध्याननिरतं विषयेभ्यः पराङ्मुखं नवविशास्त्रेषु निष्णातं चन्द्रशेखरभारतीं विवेकिनं महाप्रज्ञं धैर्योदार्यक्षमानिधिं सदाभिनव पूर्वतं विद्यातीर्थगुरुं भजे। अज्ञानान्यान्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये। विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विदुशेखरभारतीम्। अपारकरुणासिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहं। कल्पनाप्रदयाधनेन त्यागेनैके परैरागनीतं गुहायां विद्वाजयेतद्यतयो विशन्ति। वेदान्तविज्ञानसुनिश्चितार्थात् सन्न्यासयोगाकृतयशुद्धसत्ताः ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ते सर्वे। प्रक्रम्य पापं परमे
तदुपासितव्यम् यो वेदालोस्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः श्रीमत्परमहंसपरिव्राजकाचार्यवर्य पदवाक्यप्रमाणपारावारपालेन यमनियमासनप्राणायाम प्रत्याहारधारणाध्यानसमाधिष्ठानयोगानुष्ठाननिष्ठा तपस्यक्रमवर्ये अनाद्यविच्छिन्न श्रीशङ्कराचार्यगुरुपरम्परा प्राप्ता षड्दर्शनस्थापनाचार्य व्याख्यानसिंहासनाधीश्वर सकलनिगमानमसारणत्रय सांख्यत्रय प्रतिपादक वैदिक मार्ग प्रवर्तक सर्वतंत्र स्वतंत्र आदिराजधानी विद्यानगर महाराजधानी कर्नाटक सिंहासन प्रतिष्ठापनाचार्य श्रीमद्राजाधिराज गुरु भूमंडलाचार्य ऋषशृंगपरवराधीश्वर तुंगभद्रातीरवासी श्रीमद्विद्याशंकरपादपद्माराधक श्रीमज्जगद्गुरु श्रीमद्विनव विद्यातीर्थ महास्वामी गुरुनगरसंजात श्रीमज्जगद्गुरु श्री श्री भारती तीर्थ महास्वामिना संजात श्रीमज्जगद्गुरु श्री श्री विधुनगर भारती महास्वामिना शरणारविन्दयोः साष्टांग प्रणामान् समर्पयामः। ओम स्वस्ति श्रीमदखिल भूमण्डलालंकार त्रयस्त्रिंशत्कोटि देवता सेवित श्री कामाक्षी देवी श्रीमदेकाम्रनाथ श्री महादेवी सनाथ श्री हस्तिगिरिनाथ साक्षात्कार दीक्षान हत्यवत नामांकित कांची दिव्य क्षेत्रे शारदा मठ संस्थितानां अतुलित सुधार समाधुर्य कमलासन कामिनी धम्मिल्ल संपूर्ण मल्लिका निश्चिन्न मकरंद झरी सौपस्तिक वाग्नियुग्म विजृंभणानंद तुद्दिलित मनीषी मंडलानां अनवरताद्वैत विद्या विनोद रसिकानां निरंतरालकृति शांतिदान्ति भोगनां सकल भुवनचक्र प्रतिष्ठापक श्रीचक्र प्रतिष्ठा विख्यातयोगकृतानां निखिल पाषण्ड षण्ड घण्टकोद्घाटनेन विशदीकृत वेद वेदान्त मार्ग जन्मद प्रतिष्ठापकाचार्याणां श्रीमत्परमहंसपरिव्राजकाचार्यवर्य श्रीमज्जगद्गुरु श्रीमच्छङ्कर भगवत्पादाचार्याणां अधिष्ठाने सिंहासनाभिषिक्त श्रीमच्चन्द्रशेखरेन्द्र सरस्वती संयमीन्द्राणां अन्तेवासिवर्य श्रीमज्जयेन्द्र सरस्वती श्रीपादानां परन्तेवासिवर्य श्रीमच्छङ्कर विजयेन्द्र सरस्वती श्रीपादानां च चरणकविनयोः साष्टांग प्रणामान् समर्पयामः। ॐ नमो नमो नमः शिवाय श्रीमदात्मने गुणैकसिन्धवे नमः शिवाय धामलेशदूतकोकबन्धवे नमः शिवाय नामशोषितानमद्भवान्धवे नमः शिवाय पामरेतरप्रधानबन्धवे नमः शिवाय कालभीतविप्रभालपालते नमः शिवाय शूलभिन्नदुष्टदक्षपालते नमः शिवाय मूलकारणाय कालकालते नमः शिवाय पालयाधुना दयालवालते नमः शिवाय। ॐ नमो नमो नमः शिवाय इष्टवस्तुमुख्यधानहेतवे नमः शिवाय दुष्टदैत्यवंशधूमकेतवे नमः शिवाय सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय अष्टमूर्तये वृषेन्द्रकेतवे नमः शिवाय आपदद्रिपेधटङ्कहस्तते नमः शिवाय पापहरि दिव्यसिन्धुमस्तते नमः शिवाय पापधारिणी लसन्नमस्तते नमः शिवाय शापदोषखण्डनप्रशस्तते नमः शिवाय। ॐ नमो नमो नमः शिवाय। मङ्गलं गिरिजाम्बिका संगा करुणां तरङ्गा मदनमदहर साम्ब शिवलिङ्गा
मङ्गलं गिरिजाम्बिका सङ्गा करुणां तरङ्गा मदनमदहर साम्ब शिवलिङ्गा मङ्गलाङ्गसुषुङ्गवृषभतुरङ्गजितमातङ्गसङ्गर तङ्गनिर्जितदनुज भवभयभङ्गधृत गङ्गां तरङ्गा मङ्गलं गिरिजाम्बिका सङ्गा करुणां तरङ्गा मदनमदहर साम्ब शिवलिङ्गा नीललोहितभस्ममयफाला हरकालकाला फाललोचनकलितफणिजाला नीललोहितभस्ममयफाला हरकालकाला फाललोचनकलितफणिजाला फालिताखिलललितललिता डोलसद्गुणजालकरतल शूलनटपरिपाल देवदयालवाल सुशील जय जय मङ्गलं गिरिजाम्बिका सङ्गा करुणां तरङ्गा मदनमदहर साम्ब शिवलिङ्गा चण्डिकाप्रियचण्डभुजदण्डा राकेन्दुमण्डल मण्डिताभ्रकिरीटजधरुण्डा चण्डिकाप्रियचण्डभुजदण्डा राकेन्दुमण्डल मण्डिताभ्रकिरीटजधरुण्डा ढण्डिढिण्डिमढमरुनादमजाण्डभाण्डमुनिण्ड चण्डधर शङ्खं म्रोगे अखण्डताण्डवलीलसल्पुम मङ्गलं गिरिजाम्बिका सङ्गा करुणां तरङ्गा मदनमदहर साम्ब शिवलिङ्गा पार्वती पतिं प्रणौमि सततं पार्वती पतिं प्रणौमि सततं पार्वती पतिं प्रणौमि सततम् आश्रितजनमन्दारं शशिधरं पार्वती पतिं प्रणौमि सततम् आश्रितजनमन्दारं शशिधरं पार्वती पतिं प्रणौमि सततम् आश्रितजनमन्दारं शशिधरं पार्वती पतिं प्रणौमि सततम् पर्वतराजनुतपदाम्बुजं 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 भद्रप्रदकैलास विराजं पर्वतराजनुतपदाम्बुजं भद्रप्रदकैलास विराजं गर्वितत्रिपुरादिहरचतुरम् गर्वितत्रिपुरादिहरचतुरं गुरुगुहवन्दितशिवशङ्करं गर्वितत्रिपुरादिहरचतुरं गुरुगुहवन्दितशिवशङ्करं पार्वती पतिं प्रणौमि सततम् आश्रितजनमन्दारं शशिधरं पार्वती पतिं प्रणौमि सततम्।
Let's
రస పానము చేసి రంజిల్లవేవో మనసాయ రాగ సుధాయ రస పానము చేసి రంజిల్లవేవో మనసాయ రాగ సుధాయ రస याग योग त्याग भोग फल संगे याग योग त्याग भोग फल संगे राग सुधा रस पान मुझे रंजिल्लवे ओ मनसाय राग सुधाय रस सदाशिवमय मगु नादोंकार स्वर सदाशिवमय मगु नादोंकार स्वर विदुलु जीवन्मुक्तुलनियु త్యాగరాజు తెలియు విదులు జీవన్ముక్తులనియు త్యాగరాజు తెలియు రాగ సుధాయ రస పానము చేసి రంజిల్లవేవో మనసాయ రాగ సుధాయ రస చంద్రచూడ శివ శంకర
कञ्जदलायताक्षी कामाक्षी कञ्जदलायताक्षी कामाक्षी कञ्जदलायताक्षी कामाक्षी कमला मनोहरी त्रिपुरसुन्दरी कञ्जदलायताक्षी कामाक्षी कमला मनोहरी त्रिपुरसुन्दरी कञ्जदलायताक्षी कुञ्जलगमने मणिमण्डितमञ्जुलचरणे कुञ्जलगमने मणिमण्डितमञ्जुलचरणे मामव शिवपञ्जरसुखि पङ्कजमुखि गुरुगुहरञ्जनि दुरितभञ्जनि निरञ्जनी कञ्जदलायताक्षी मामव शिवपञ्जरसुखि पङ्कजमुखि गुरुगुहरञ्जनि दुरितभञ्जनि निरञ्जनी कञ्जदलायताक्षी कामाक्षी कमला मनोहरी त्रिपुरसुन्दरी कञ्जदलायताक्षी राकाशशिवदने सूरदने राकाशशिवदने सूरदने रक्षितमदने रत्नसदने राकाशशिवदने सूरदने रक्षितमदने रत्नसदने श्रीकाञ्चनवसने सुरसने शृङ्गाराश्रयमन्दहसने श्रीकाञ्चनवसने सुरसने शृङ्गाराश्रयमन्दहसने एकालेकाक्षरि भुवनेश्वरि एकानन्दामृतझरि भास्वरि एकालेकाक्षरि भुवनेश्वरि एकानन्दामृतझरि भास्वरि एकाग्रमनोलयकरि श्रीकरि एकाम्रेश गृहेश्वरि शङ्करि कञ्जदलायताक्षी एकालेकाक्षरि भुवनेश्वरि एकानन्दामृतझरि भास्वरि एकाग्रमनोलयकरि श्रीकरि एकाम्रेश गृहेश्वरि शङ्करि कञ्जदलायताक्षी कामाक्षी कमला मनोहरि त्रिपुरसुन्दरी कञ्जदलायताक्षी
सेव्यमान पावनाम्बि पङ्कजं ज्ञानयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीथिनाथदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवं भजे शूलदण्डपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुरादिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिप्पलन्मनोज्ञ एव किङ्किणीलसत्कटिं काशिकापुरादिनाथकालभैरवं भजे धर्मसेतुपालकं स्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळकं श्रमोक्षणं काशिकापुरादिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाटकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धनं काशिकापुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथकालभैरवं भजे काशिकापुरादिनाथकालभैरवं भजे कालभैरवं भजे कालभैरवं भजे नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगः। श्रीभगवानुवाच अर्जुन उवाच एवं सततयुक्ताये भक्ताः स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं संनियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। केशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्तौ उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात्। भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मनः धत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मां विच्छाप्तुं धनञ्जय। अभ्यासेभ्य समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः तव कर्मफलत्यागं ततः क्रियतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः कर्ण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी
सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मयि अर्पितमनो बुद्धिः मामे वैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तये मनो द्विजते लोकः लोकानो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः सः मे प्रियः अनपेक्षः सुचिर्दक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः समशत्रौ च मित्रे च तथा मानावमानयोः शीतोष्णसुखदुःखेषु तमः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धानामस्परमाः भक्तास्तेऽतीव मे प्रियाः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः श्रीकृष्णपरब्रह्मणे नमः। जलप्रवाहपावितस्थले गलेवलं विलम्बिताम्बुजङ्गतुङ्गमालिकां टमड्ढमड्ढमड्ढमन्निनादमर्वयं चकारचण्डताण्डवं तनोतु नः शिवा शिवम् जटाकटाः सम्भ्रमभ्रमन्निलिम्पनिर्झरी विलोलवीचिवल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलल्ललाटकट्टपावते किशोरचन्द्रशेखरे रतिप्रतिक्षणं मम धराधरेन्द्रनन्दिनी विल
विलासबन्धु बन्धुरस्फुरद्धिदन्तसन्तति प्रमोदमानमानसे कृपाकटाक्षधोरणे निरुद्धदुद्धरापदि क्वचित् दिगम्बरे मनोविनोदमेतु वस्तुनि जटाभुजङ्गपिङ्गलस्फुरध्रनामनि प्रभाककम्पकुङ्कुमध्रवप्रदीप्तदिग्वधूमुखे मधान्तसिन्धुरस्फुरत्रमुद्धरीयमेधुरे मनोविनोदमद्भुतं सहस्रलोचनप्रभृत्य शेषलेखशेखरप्रसून्नधूलिधूरणी विदूसनां गृहीतभु भुजङ्गराजमालयानि भद्रजाटजूटकाशिरैचिराय जायतां चकोरबन्धुशेखर ललाटचत्वलज्वलद्धनञ्जयस्फुलिङ्गपाविपीतपञ्चसायकं नमन्निलिम्पनायकं सुधामयूखलेखया विराजमानशेखरं महाकपालिसम्पदे शिरोजतालमस्तु नः करालपालपट्टिकाधगद्धगद्धगज्वलद्धनञ्जयाहुतीकृतप्रचण्डपञ्चसायके धराधरेन्द्रनन्दिनी कुजाग्रचित्रपत्रका प्रकल्पनैकशिल्पिनी त्रिलोचने रतिर्मम नवीनमेघमण्डले निरुद्धितुज्वरस्फुरत्कुहूनिशीतिनीतम प्रबन्धबन्धकन्धर विलिम्पनिर्जरीधरस्तुनाटसिन्धुर कलानिधानबन्धुरश्रियं जगद्दुरन्धर प्रफुल्लनीलपङ्कज प्रपञ्चकालिमच्छटा रदम्बिकण्ठकन्धरि रचिप्रबद्धकन्दरं स्मरच्चिदं पुरच्चिदं भवच्चिदं मखच्चिदं गजच्चिदान्तकच्चिदं तमन्तकच्चिदं भजे अखर्व सर्वमङ्गला कलाकदम्भमञ्जरी रसप्रवाहमाधुरी विजृम्भणा मधुव्रतं स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्धकान्तकं तमन्तकान्तकं भजे जयत्वदभ्रमिभ्रमभ्रमद्भुजङ्गमस्सतु दिमिद्धिमिद्धिमिर्भमत्करालभाव्यहव्यवद्दिमिद्धिमिद्धिमिद्नमृतङ्गतुङ्गमङ्गल ध्वनिक्रमप्रवर्तितप्रचण्डताण्डव शिव दृशद्विचित्रकल्पयोर्भुजङ्गमौक्तिकस्रजो घरिष्ठरत्नलोष्टयो सुहृद्विपक्षपक्षयो तृणारविन्दचक्षुषो प्रजामनी महेन्द्रयो समप्रभक्तयत्नः कदा सदाशिवं भजे कदा विलिम्पनिर्झरी कुञ्जकोटले वसन् विमुक्तदुर्मतिः सदा शिरस्थमञ्जलिं वहन् विमुक्तलोललोचनो ललामभाललग्नकः शिवेति मन्त्रमुच्चरन् सदा सुखी भवाम्यहम् स्मेरचारुमुखमण्डलं विमलगण्डलं मणिवकुण्डलं हारधामपरिशोभमानभुज भारभीरुधनुमध्यमां वीरगर्वहरनूपुरां विविधकारणेश वरपीठिकां मारवैरिसहचारिणीं मनसि भावयामि परदेवतां भूरिभारधरकुण्डलीन्द्रनिबद्धभूवलय पीठिकां वारिरासिमणि
पद्मरागमणिमेखलावलयनिशोभितनितम्बिनीं पद्मसम्भव सदा शिवान्तमय पञ्चरत्नपदपीठिकां पद्मिनीं प्रणवरूपिणीं मनसि भावयामि परदेवताम् आगम प्रणवपीठिकामलवर्णमङ्गलशरीरिणीम् आगमावयवशोभिनीमखिलवेदसारकुट शेखरीं मूलमन्त्रमुखमण्डलमुदितनादबिन्दुनवयौवनां मातृकां त्रिपुरसुन्दरीं मनसि भावयामि परदेवताम् कालिकातिमिरकुण्डलङ्कधनभृङ्गमङ्गलविराजिनीं चूलिकाशिखरमालिकावलयमल्लिकाशुरभिसौरभां कालिका मधुरमन्दमण्डलमनोहरानवसरवरुणां कालिकामखिलनायकां मनसि भावयामि परदेवताम् नित्य చక్కని తల్లికి చాంగుబడ తన చక్కెర మోవికి చాంగుబడ కులికడి మురిపెపు కుమ్మరించుతన సలుపు చూపులకు చాంగుబడ కులికడి మురిపెపు కుమ్మరించుతన సలుపు చూపులకు చాంగుబడ పలుకుల సలపల పతితో గసరడి చలముడాలుకకు చాంగుబడ చక్కని తల్లికి చాంగుబడ తన చక్కెర మోవికి చాంగుబడ చక్కని తల్లికి చాంగుబడ కిన్నెరతో పతికెలను నిలుచుతన చున్ను మెరుకులకు చాంగుబడ కిన్నెరతో పతికెలను నిలుచుతన చున్ను మెరుకులకు చాంగుబడ ఉన్నతి పసిపై ఓరకిని నిలుచుతనను నప్పు నడిమికి చాంగుబడ చక్కని తల్లికి చాంగుబడ తన చక్కెర మోవికి చాంగుబడ చక్కని తల్లికి చాంగుబడ తన చక్కెర మోవికి చాంగుబడ జంధ్యపు ముత్యపు సరళ హారములు చందన గంధికి చాంగుబడ గం గం గణపతి గం గం గణపతి గం గణపతయే నమః గం గం గణపతి గం గం గణపతి గం గణపతయే నమః एकदन्ताय वक्रतुण्डाय श्रीगणेशाय नमः मोदहस्ताय रक्तवर्णाय लम्बोदराय नमः हस्तिवदनाय सूक्ष्मनेत्राय सर्पसूत्राय नमः बुद्धिप्रदाय सिद्धिनादाय पाशहस्ताय नमः गं गं गणपति गं गं गणपति गं गणपतये नमः अर्करूपाय नाट्यप्रियाय गौरीसुताय नमः दुर्गप्रियाय दुरितदूराय दुःखहरणाय नमः प्रथमवन्द्याय पापनाशाय परमात्मने नमः सकलविद्याय साधुवन्द्याय सच्चिदानन्दाय नमः गं गं गणपति गं गं गणपति गं गणपतये नमः నీలకందర దివ్యమందిర ఉమాసుందర దేవా
ఫాలలోచన భస్మరంజన భుజగభూషణ దేవా యోగకర్మాది నిర్వికల్పాది నిర్మలానంద భావా సర్వభక్తాలి సకల లోకాలి ముక్తి పదమే నీ సేవా నిత్య పూజలే అందు బృందము నీదు వంశము కాదా నీలకందరా నీలకందర దివ్య మందిర ఉమా సుందర దేవా ఫాలలోచన భస్మరంజన భుజగభూషణ దేవా యోగకర్మాది నిర్వికల్పాది నిర్మలానంద భావా సర్వభక్తాలి సకల లోకాలి ముక్తి పదమే నీ సేవా నిత్య పూజలే అందు బృందము నీదు వంశము కాదా నీలకంధరా. సకల సంధాత్రి పార్వతీదేవి సగమై నిలిచెనీయదను అర్ధనారీశ్వరమ్మై ప్రకృతే దివ్య శక్తిలా నీకు తోడై నిన్ను నిలిపేను సృష్టికే మూల రూపై దాహార్తితో ధరసొక్కగా దాహార్తితో ధరసొక్కగా నింగి నుండి నీదు జటను చొరబడి ఇలను కాచనే సురగంగా. ఓం హర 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 నీలకంధరా. వాగర్థావివ సంపృక్తౌ వాగర్థ ప్రతిపత్తయే జగతః పితరౌ వందే పార్వతే పరమేశ్వరౌ వందే పార్వతీ పరమేశ్వరౌ. సోమేన సారాజ్ఞాన యస్మై కరోతి బ్రాహ్మణస్వం రాజన్వారయామసి స్వాహా. జోష్ణేమావర్ధంతవాంగిరః జిమ్నైర్వాజేభిరాగతః స్వాహా. విష్ణుభ్యాం ఇదం నమః. ఓం వాజిష్టమే ప్రథమష్టమే ప్రియదిష్టమే ప్రసిద్ధిష్టమే ధీరిష్టమే ప్రదష్టమే స్వరష్టమే శ్లోకష్టమే శ్రావష్టమే సుధిష్టమే జ్యోతిష్టమే సువష్టమే ప్రాణష్టమే పానష్టమే ధీరంజమే వాక్షమే మనష్టమే చక్షుష్టమే శ్రోత్రంజమే దక్షష్టమే బలంజమే ఔలిష్టమే సహస్రమే ఆయుష్టమే ధనష్టమే ధర్మజమే వర్మజమే కానిజమే స్థానిజమే పరోగంశమే శరీరానిజమే చైత్యంజమే ఆధిపత్యంజమే మన్నష్టమే భామష్టమే మచ్చమే భక్తమే జయమాజమే మహిమాజమే వరిమాజమే ప్రతిమాజమే వృద్ధంజమే వృద్ధింజమే సత్యంజమే శ్రద్ధాజమే జగచ్చమే ధనంజమే మహచ్చమే విహిచ్చమే క్రీడాజమే మోదచ్చమే జాతజ్జమే నిశమానంజమే భోక్తంజమే దుర్గంజమే ముక్తంజమే వేద్యంజమే భవిష్యత్జమే దుగంజమే దుమదంజమే రద్ధంజమే రద్ధచ్చమే కృతంజమే కృతిష్టమే మదిష్టమే సమదిష్టమే సంజమే మేష్టమే ప్రియంజమే కామచ్చమే కామచ్చమే ధౌమనహంచమే భద్రంజమే శ్రేయచ్చమే వత్సచ్చమే యచ్చమే భవిష్యమే ధర్తాజమే క్షేమచ్చమే ప్రతిష్టమే విష్ణుంజమే మహచ్చమే సంయచ్చమే జ్ఞాతంజమే ధోచ్చమే ప్రధోచ్చమే ధీరంజమే లయస్మృతంజమే అమృతంజమే స్పంజమే రామయచ్చమే జీవాతుష్టమే దీర్ఘాయుత్తుంజమే మృత్యుంజమే భయంజమే సుషాజమే సుదినంజమే ఊర్జమే సముదాజమే వయస్సమే రథచ్చమే ఘృతంజమే మధుజమే మధుజమే సర్వీష్టమే రైత్యమే మృత్యుంజమే జైత్యుంజమే ఆవుభ్యజమే విభజమే ప్రభుజమే భోజమే భోజచ్చమే భోజంజమే భోజనంజమే గీచ్చమే గోయవాచమే అన్నంజమే క్షిచ్చమే ప్రియచ్చమే వాచమే మాజాచమే జలాచమే మృగాచమే గర్వాచమే గోధుమా మధురాచమే ప్రేమవచ్చమే నమచ్చమే శ్యామాగాచమే నివారాచమే కృష్ణాచమే మృత్యాచమే గ్రయచ్చమే పర్వతాచమే నిజదాచమే వనస్పతిచ్చమే హిరణ్యచమే యచ్చమే దీర్ఘచమే దురుచ్చమే అవచ్చమే వీరచ్చమే ఓషధచ్చమే కృష్ణవచ్చంజమే కృష్ణవచ్చంజమే గ్రామ్యాచమే పుష్పారణ్యాచే యజ్ఞేన గుందా మిత్తంజమే మిత్తిచ్చమే భూతంజమే భూతిచ్చమే వసంజమే వసంజమే యర్మజమే యచ్చమే యచ్చమే అగ్నిచ్చమే ఇంద్రచ్చమే సోమచ్చమే ఇంద్రచ్చమే విదాచమే ఇంద్రచ్చమే సరస్వతీచమే ఇంద్రచ్చమే భూషాచమే ఇంద్రచ్చమే బృహస్పతిచ్చమే ఇంద్రచ్చమే మిత్రచ్చమే ఇంద్రచ్చమే వరుణచ్చమే ఇంద్రచ్చమే సుప్రాజమే విష్ణుచ్చమే ఇంద్రచ్చమే శుభోజమే ఇంద్రచ్చమే మృగచ్చమే ఇంద్రచ్చమే విశ్వేశమే దేవా ఇంద్రచ్చమే పృథివీచమే ఇంద్రచ్చమే అంతరిక్షంజమే
अगम सच्चमे विष्णुचमे धाम सच्चमे दिवसच्चो अगम सच्चमे इंद्रियामच्चमे इंद्रवाय वच्चमे मैत्रावरणच्चमे सच्चमे विधेयमाग्रे वैष्णदेवच्चमे धर्मच्चमे वैष्णवच्चमे दिखाच्चमे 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 अर्तलियाच्चमे महेन्द्रच्चमे नित्यच्चमे दाविच्चमे दासुच्चमे मौष्णच्चमे वाद्यवदच्चमे हरियोजनच्चमे यद्वच्चमे परेच्चमे वेदिच्चमे नित्याच्चमे दच्चमे दुधाच्चमे गावाच्चमे सुरच्चमे अमराच्चमे धशमयच्चमे आयव्याच्चमे मुखुच्चमे ध्वनियच्चमे धन्यमे वृद्धाच्चमे घाच्चमे ददच्चमे पुराणाच्चमे वृद्धाच्चमे वृद्धच्चमे स्वा अग्निच्चमे घर्मच्चमे कच्चमे दौर्जच्चमे प्राणच्चमे क्षमे धच्चमे पृथिवीच्चमे दिदिच्चमे दिदिच्चमे ज्योतिच्चमे चक्रे गंगोदयादिच्चमे ज्ञानगुणनामच्चमे इदिच्चमे दीप्ताच्चमे नवच्चमे दच्चमे प्रदञ्चमे होरात्र्यो वृक्षामरात्रधन्दनेजमे ज्ञानगुणवेदा धर्माच्चमे वत्साच्चमे त्रिविच्चमे त्रिविच्चमे ज्योतिच्चमे मन्नाविच्चमे मन्नाविच्चमे तत्सच्चमे दुर्गावच्चमे ज्योतिच्चमे चवाच्चमे ज्योतिच्चमे झागमे झागमे मृत्युमे वेदमे निपाञ्चमे धनश्चमे आयुर्ज्ञानगुणनाम प्राणात् स्वस्ति श्रद्धा मेधां विद्यां बुद्धिं श्रियं बलं आयुष्यं तेजः आरोग्यं देहि मे यवाहन श्रियं देहि मे यवाहन अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभं मेस्तु ग्रहाः भवन्तु मङ्गलं वागर्थाविव सम्पृक्तौ वागर्थाधिपतये जगतः करौ वन्दे पार्वती परमेश्वरो भावो मे पुरतः सन्तु भावो मे सन्तु पृष्ठतः भावो मे सर्वतः सन्तु भवां मध्ये అందరూ మీ ప్రవర్ చెప్పి నమస్కారం చేసుకోండి. ఓం బృహస్పతి సుదస్య ఇందో ఇంద్రియావదపత్తి వందగ్రహ గ్రహామ్యగ్నా దీపగ్నేవా సజో దేవే రత్వత్ర సోమం బిభస్వా ఓం మే జీవాదుర్ మే జీవాదుశ్చర జీవాదుర్ మే జీవాదుశ్చ जीवादुश्च मे जीवादुश्च मे दीर्घायुत्वं मे दीर्घायुत्वं मे दीर्घायुत्वं मे दीर्घायुत्वं दीर्घायुत्वं मे दीर्घायुत्वं च दीर्घायुत्वं
दीर्घायुत्वं दीर्घायुत्वं च मे वेद दीर्घायुत्वं दीर्घायुत्वं च मे दीर्घायुत्वमिति दीर्घायु त्वं च मे मित्रं मे च मेन मित्रं मे मेन मित्रं च दानमित्रं मे मेन मित्रं च अनमित्रं च दानमित्रं च मे दानमित्रं अनमित्रं च मे च मे च भयं मे च भयं मे भयं मे भयं च भयं मे भयं च अभयं च भयं च मे च भयं च मे च मे च मे सुखगो सुखं मे च मे सुखं मे सुखगो सुखं मे सुखं च सुखं मे सुखं च सुखं च सुखगो सुखं च मे च सुखगो सुखं च मे सुखमिति सुखं च मे च मे शयनं मोढयं मे च मे शयनं मोढयं मे शयनं च शयनं मे शयनं च शयनं च शयनं मोढयं च मे च शयनं मोढयं च मे च मे च मे सोषा मे च मे सोषा मे सोषा मे सोषा च सोषा मे सोषा च सोषा च सोषा च मे च सोषा च मे सोषेति सोषा च मे च मे सुदिनं मे च मे सुदिनं मे सुदिनं सुदिनं मे सुदिनं च सुदिनं मे सुदिनं च सुदिनं च सुदिनं सुदिनं च मे च सुदिनं सुदिनं च मे सुदिनमिति सुदिनं च मे च मे मयिति मे अग्ना विष्णु इति वसोर्धारायाः अन्नपद इत्यन्न होमः सप्तते अग्ने समिधः सप्त जिह्वा इति विश्वप्रीः ॐ ऋतपूर्णावति वसोर्धारा मुहूर्तः मुहूर्तोऽस्मित्यनुगृह्णन्तु मुहूर्तोऽस्तु हर नमः पार्वतीपतये हर हर महादेव जय बोलो सद्गुरु महाराज की जय। मनोबुद्ध्यहङ्कारचित्तानि नाहं न कर्णं न जिह्वा न च घ्राणनेत्रे न च व्योमभूमिर्न तेजो न वायुः चिदानन्दरूपः शिवोऽहं शिवोऽहम् न च प्राणसंज्ञो न वै प्राणवायुः न वा सप्तधातुर्न वा पञ्चकोशः न वाक्पाणिपादौ न चोपस्थपायु चिदानन्दरूपः शिवोऽहं शिवोऽहम् न मे द्वेषरागौ न मे लोभमोहौ मदो नैव मे नैव मात्सर्यभावः न धर्मो न चार्दो न कामो न मोक्षः चिदानन्दरूपः शिवोऽहं शिवोऽहम् न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञाः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपः शिवोऽहं शिवोऽहम् न मृत्युर्न शङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्म न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपः शिवोऽहं
सदाशिवोऽहम्। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहार सुशोभितलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहार सुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। शारदे करुणानिधे सकलानवाम्ब सदा जनान् शारदे करुणानिधे सकलानवाम्ब सदा जनान् शारदे करुणानिधे सकलानवाम्ब सदा जनान् चारणादिमगीतवैभव पूरिता किल दीप्तते शारदे
करुणानिधे सकलानवाम्ब सदा जनान् भर्मभूषणभूषिते वररत्नमौळि विराजिते भर्मभूषणभूषिते वररत्नमौळि विराजिते शर्मदायिनि कर्ममोचनि निर्मलं कुरु मानसं शारदे करुणानिधे सकलानवाम्ब सदा जनान् हस्तसंधृतपुस्तकक्षपटी सुधाघटमुद्रिके हस्तसंधृतपुस्तकक्षपटी सुधाघटमुद्रिके कस्तवास्ति वर्णने चतुरो नर कचरोतवा शारदे करुणानिधे सकलानवाम्ब सदा जनान् शारदे करुणानिधे सकलानवाम्ब सदा जनान् शारदे करुणानिधे शारदे करुणानिधे शारदे करुणानिधे सकलानवाम्ब सदा जनान् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ सर्वेषां स्वस्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां पूर्णं भवतु सर्वेषां मङ्गलं भवतु ॐ शान्तिः शान्तिः शान्तिः।